नमः विद्याय च नमः काट्याय च नित्याय च नमः कुल्याय च रसाय च नमो नादेयाय च वैकुण्ठाय च नमः भूप्याय च वाट्याय च नमो शीघ्राय च दव्याय च नमो योग्याय योग्याय च नमो वाद्याय च रेहम्याय च नमो वासव्याय च वासवाय च नमः सोमाय च रुद्राय कारुणाय च नमः शङ्भवे च पशुपतये च नमोराय च भीमाय च नमो ग्रीवधाय च सूर्यवधाय च नमो हन्त्रे च हनीयसे च नमो वक्षेभ्यो हरिकेशेभ्यो नमस्काराय तस्मैं पकड़े रहो संगीत ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः दीर्घाय च प्रियाय च नमः दिव्याय च वैन्याय च नमः जगत्याय च रवाजाय च नमः किंशिलाय च क्षणाय च नमः कप्रदने च पुनस्ताय च नमः हिरण्याय च मृत्याय च नमो प्रियाय च घोष्याय च नमः दल्व्याय च गीयजाय व्याय च नमः काट्याय च कपदिष्टाय च नमः हृदयाय च नमः भक्तिकुल्याय च नमो लोप्याय शूलभ्याय च नमः सूर्याय ऊर्व्याय च सूर्याय च नमः वर्णाय च वर्णसदाय च नमः गुरुवाणाय च विमते च नमः आगते च प्रभुजते च नमो नमो भार्गवेभ्यो देवानां प्रदेभ्यो नमो विष्णुपतिभ्यो नमः।